श्रीभैरव उवाच देवेशि देहरक्षार्थं कारणं कथ्यतां ध्रुवम् म्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महावायुजलेषु च शृङ्गिमकरवज्रेषु ज्वरादिव्याधिवह्निषु। श्रीदेव्युवाच कथयामि शृणु प्राज्ञ बटोऽस्तु कवचं शुभम् गोपनीयं प्रयत्नेन मातृजारोपमं यथा तस्य ध्यानं त्रिधा प्रोक्तं सात्विकादिप्रभेदतः सात्विकं राजसं चैव तामसं देव तच्छृणु ध्यानम् वन्दे बालं स्फटिकसदृशं कुण्डलोद्भासि वक्त्रम् दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराद्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रम् हस्ताब्जाभ्यां बटुकमनिशं शूलखड्गौ दधानम् उद्यद्भास्करसन्निभं त्रिनयनं रक्ताङ्गरागस्रजम् स्मेरास्यं वरदं कपालमभयं शूलं दधानं करैः नीलग्रीवमुदारभूषणशतं शीतांशुचूडोज्ज्वलम् बन्धुकारुणवाससं भयहरं देवं सदा भावये ध्याये नीलाद्रिकान्तं शशिशकलधरं मुण्डमालं महेशम् दिग्वस्त्रं पिङ्गकेशं डमरुमथस्रिणीं खड्गशूलाभयानि नागं घण्टां कपालं करसरसीरुहैर्बिभ्रदं भीमदंष्ट्रम् सर्पाकल्पं त्रिनेत्रं मणिमयविलसत्किङ्किणीनूपुराढ्यम् अस्य वटुकभैरवकवचस्य महाकाल ऋषिरनुष्टुप् श्रीवटुकभैरवो देवतां बम्बीजं ह्रीं शक्तिरापदुद्धारणायेति कीलकं मम सर्वाभीष्टसिद्ध्यर्थे विनियोगः कवचम् ॐ शिरो मे भैरवः पातु ललाटं भीषणस्तथा नेत्रे च भूतहनन सारमेयानुगो भ्रुवौ भूतनाथश्च मे कर्णौ कपोलौ प्रेतवाहनः नासापुटौ तथोष्ठौ च भस्माङ्गसर्वभूषणः भीषणास्यो ममास्यं च शक्तिहस्तो गलं मम स्कन्धौ दैत्यरिपुः पातु बाहु अतुलविक्रमः पाणिकपाली मे पातु मुण्डमालाधरो हृदम् वक्षस्थलं तथा शान्तः कामचारी स्तनं मम उदरं च समेतुष्ट क्षेत्रेश पाश्वतस्तथा क्षेत्रपालपृष्ठदेशं क्षेत्राख्यो नाभितस्तथा कटिं पापौघनाशश्च बटुकोलिङ्गदेशकम् गुदं रक्षाकरः पातु ऊरू रक्षाकरः सदा जानू च घुर्घुरारावो जङ्घे रक्षतु रक्तपः गुल्फौ च पादुकासिद्धः पादपृष्ठं सुरेश्वरः आपादमस्तकं चैव आपदुद्धारणस्तथा सहस्रारे महापद्मे कर्पूरधवलो गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मे दिशि रक्षतु सर्वदा आज्ञा
आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु मामुन्मत्तस्तु पश्चिमे वायव्यां मे कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरवः पातुत्तरस्यां दिशि सर्वदा संहार भैरवः पातु दिश्यैशान्यां महेश्वरः ऊर्ध्वे पातु विधाता वै पाताले नन्दिको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः वामदेवोऽवतु प्रीतो रणे घोरे तथावतु जले तत्पुरुषः पातु स्थले पातु गुरुः सदा डाकिनी पुत्रकः पातु दारां स्तुलाकिनी सुतः पातु साकलको भ्रातृन् श्रियं मे सततं गिरः लाकिनी पुत्रकः पातु पशूनश्वानजांस्तथा महाकालोऽवतु छत्रं सैन्यं वैकालभैरवः राज्यं राज्यश्रियं पायात् भैरवो भीतिहारकः रक्षाहीनं तु यस्थानं वर्जितं कवचेन च तत्सर्वं रक्ष मे देव त्वं यतः सर्वरक्षकः एतत् कवचमीशान तव स्नेहात् प्रकाशितं नाख्येयं नरलोकेषु सारभूतं च सुश्रियं यस्मै कस्मै न दातव्यं कवचेशं सुदुर्लभं न देयं परशिष्येभ्यः कृपणेभ्यश्च शङ्करः यो ददाति निषिद्धेभ्यः स वै भ्रष्टो भवेद्ध्रुवम् अनेन कवचेशेन रक्षां कृत्वा द्विजोत्तमः विचरन्यत्र कुत्रापि विघ्नौघ्यै प्राप्यते न सः मन्त्रेण म्रियते योगी कवचं यन्न रक्षितः तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसा भूर्जेरम्भात्वजेवापि लिखित्वा विधिवत् प्रभो धारयेत् पाठयेद्वापि सम्पठेद्वापि नित्यशः सम्प्राप्नोति प्रभावं वै कवचस्यास्य वर्णितम् नमो भैरवदेवाय सारभूताय वै नमः नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः इति विश्वसारोद्धारतन्त्रे आपदुद्धारकल्पे भैरव भैरवी संवादे वटुक भैरव कवचं समाप्तम्।